हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शंकर अर्धांगिनी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी
कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया
तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी
यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गिनी यथा त्वं शङ्करप्रिय तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्।
हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्कर अर्धाङ्गिनी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्।